शनि अरिष्टे तु संप्राप्ते शनिपूजां कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणीपीड उपशान्तये। ओम शन्नो देवीरभिष्टय आपो भवन्तु पीतये शय्योरभिश्रवन्तु नः। सूर्यग्रहस्य पश्चिमदिग्भागे वज्राकारमण्डले शनैश्चरमावाहयामि स्थापयामि पूजयामि। तद्दक्षिणे ब्रह्माणम् ओम ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह सबुध्निया उपमास्य विष्ठा सतश्च योनिमसतश्च विवह। शनैश्चरग्रहस्य दक्षिणभागे तदधिदैवतं ब्रह्माणमावाहयामि स्थापयामि पूजयामि। చెప్పండి। ఏ హి రాహో మహావీర సుస్థిరో భవ విష్ఠరే పూజాం గృహాణ కృష్ణాభ సర్వ ఆభరణ భూషిత రాహు అరిష్టేతు సంప్రాప్తే రాహుపూజాం కారయేత్ రాహుధ్యానం ప్రవక్ష్యామి చక్షుః పీడ उपशान्तये। ओम कयानश्चित्र आभवदूते सदा वृतः सखा कया सचिष्ठया वृताः। सूर्यग्रहस्य नैऋत्यदिग्भागे दण्डाकारमण्डले राहुमावाहयामि स्थापयामि पूजयामि। तद्दक्षिणे शेषम् ओम शन्नो निधत्तां तपसो जिहत्तां स्वयंभुरग्रे मृते अमृताय नमः। राहुग्रहस्य दक्षिणभागे तदधिदैवतं शेषमावाहयामि स्थापयामि पूजयामि। చెప్పండి। ఏహి కేతో మహాతేజ సుస్థిరో భవ విష్టరే పూజాం గృహాణ ధూమ్రాభ సర్వ ఆభరణ భూషిత కేతు అరిష్టేతు సంప్రాప్తే కేతుపూజాం కారయేత్ కేతుధ్యానం ప్రవక్ష్యామి జ్ఞానపీడ ఉపశాంతయే। ओम केतुं कृण्वन्न केतवे पेशो मर्या पेशसे समुषद्भिरजायथाः। सूर्यग्रहस्य वायव्यदिग्भागे ध्वजाकारमण्डले केतुमावाहयामि स्थापयामि पूजयामि। ओम तद्दक्षिणे यमं यमोदाधार पृथिवीं यमोद्यामुत सूर्यः यमः सर्वमृत्युस्तेन प्राणानां वायूनां। केतुग्रहस्य दक्षिणभागे तदधिदैवतं यममावाहयामि स्थापयामि पूजयामि। ओम प्राच्यामिन्द्रं त्रातारमिन्द्रममितारमिन्द्रगुं हवे हवे सुहवगुं सोरमिन्द्रं हुवेनु चक्रं पुरुहूतमिन्द्रगु स्वस्ति नो मघवाधात्विन्द्रः। ओम इन्द्रमावाहयामि स्थापयामि पूजयामि। इन्द्रमावाहयामि स्थापयामि पूजयामि। ओम ओम अग्निर्मूर्धादिवः ककुत्पतिः पृथिव्या अयम् अपागुं रेतागुं सिजिन्वति। ओम अपागुं रेतागुं सिजिन्वति। ओम अग्निमावाहयामि स्थापयामि पूजयामि। ओम आयंगौः पृश्निरक्रमीदसनन्मातरं पुनः पितरं च प्रयन् सुवः। ओम यममावाहयामि स्थापयामि पूजयामि। ओम वसवः प्रथमो देवतानागुंसोऽस्य प्रजां पशून् पाहि अतो देवेभ्यः पशुभिर्यो वै वसवस्वस्त्यस्तु। ओम निरुरुतिमावाहयामि स्थापयामि पूजयामि। ओम एते शतं वरुणये सहस्रं यज्ञियाः पाशा वितताः पुरुत्रा तेभ्यो न इन्द्रः सवितोत विष्णुर्विश्वे देवा मुञ्चन्तु मरुतः स्वस्त्या। ओम वरुणमावाहयामि स्थापयामि पूजयामि। वरुणमावाहयामि स्थापयामि पूजयामि। ओम मरुतः परमात्मा परमागतिः परं ब्रह्म परं योगं परमात्मानं मन्ये अजरं योऽग्निरहमन्नं वायवे। ओम वायुमावाहयामि स्थापयामि पूजयामि। वायुमावाहयामि स्थापयामि पूजयामि। ओम मिश्रवाससः कौबेरकारक्षो राजेन प्रेषिताः ग्रामगुं सजानयो गच्छन्ति इच्छन्तो परिदाकृतान्। ओम कुबेरमावाहयामि स्थापयामि पूजयामि। ॐ ईशानः सर्वलोकानां त्र्यम्बकः सर्वविद्यानां न द्वितीयो भवोद्भवाय। ॐ ईशानमावाहयामि स्थापयामि पूजयामि। ईशानमावाहयामि स्थापयामि पूजयामि। ఇలా మధ్యలో ओमिदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य भागं सुरे। आयातु भगवान् पुरुषः सकणः ससैन्यः सश्रीसहायः सह देवताभिर्मन्यतां यस्तु गरुडरथो नित्यं ऋषिभिश्चानुगामिनं तमजं पुण्डरीकाक्षं भगवन्तं ॐ द्रव्यम्। ॐ विष्णुमावाहयामि ॐ पुरुषमावाहयामि ॐ सत्यमावाहयामि ॐ अच्युतमावाहयामि ॐ अनिरुद्धमावाहयामि। ॐ श्रिये जातश्रिया निर्याय श्रियं वयो जरितृभ्यो ददाति श्रियं वशानाममृतत्वमायन् भवन्ति सत्या समिधामि तद्रौ। आयातु भगवती देवी श्री सुवर्णवर्णा सगणा सैन्या परमपुरुषसहाया सह देवताभिरनुमन्यतां या पद्मासना पद्महस्ता हंसनिर्याख्यवाहिनी नित्यं ऋषिभिश्चानुगामिनीं तामजां पुण्डरीकनयनां भगवतीं श्रीं। ॐ श्रियमावाहयामि ॐ धृतिमावाहयामि ॐ पवित्रीमावाहयामि ॐ प्रमोदायिनीमावाहयामि। ॐ मेदिनी देवी वसुंधरी स्याद् वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं विष्णुर्मनः। ॐ आयातु भगवती देवी हरिणी श्यामवर्णा सगणा सैन्या परमपुरुषसहाया सह देवताभिरनुमन्यतां या नीलोत्पलासना नीलोत्पलहस्ता महाचातकवाहिनीं नित्यं ऋषिभिश्चानुगामिनीं तामजां नीलोत्पलनेत्रीं भगवतीं लं। ॐ हरिणीमावाहयामि ॐ पौष्णीमावाहयामि ॐ क्षोणीमावाहयामि ॐ महीमावाहयामि। ॐ शन्नो देवीरभिष्टयापो भवन्तु पीतये शय्योरभिश्रवन्तु नः क्षीरे अथर्ववेदमावाहयामि। दध्नि దాని మీద మామిడి కొమ్మతో ఇలా పెట్టండి। इषेत्वोर्जेत्वा वायवस्थोपायवस्थदेवो वस्सविता प्रार्पयतु श्रेष्ठतमाय कर्मण आप्यायध्वमग्निया देवभागमूर्जस्वतीः पयस्वतीः प्रजावतीरणमेव अयक्ष्मामावस्तेन ईशतमाघसगुंसो रुद्रस्य हेतिः परिवोरुणक्तु ध्रुवा अस्मिन् गोपतौ स्यात् बह्वीर्यजमानस्य पशून् पाहि। दध्नि नीलजलन्नाल् दध्नि यजुर्वेदमावाहयामि दधिमावाहयामि इष्टमावाहयामि मिश्रमावाहयामि घृते सामवेदम्। ओमग्नायाहि वीतये गृणानो हव्यदातये निहोता तत्सि बर्हिषि। नालुसार्లు నీళ్ళు చల్లండి। ఓం ఘృతమావాహయామి స్నామవేదమావాహయామి యజ్ఞమావాహయామి మిశ్రమ వజ్రమావాహయామి మధుని ఋగ్వేదం। ఓం అగ్నిమీళే పురోహితం యజ్ఞస్య దేవం ఋత్విజం హోతారం రత్నధాతమం। అలా నాలుగుసార్లు ఆవాహన చేయండి। ఓం మధు ఆవాహయామి ఓం ఋగ్వేదమావాహయామి ఓం క్రతుమావాహయామి ఓం ఇష్టమావాహయామి శర్కరే। ఓమిదం విష్ణుర్విచక్రమే త్రేధా నిదదే పదం సమూఢమస్య పాగుం సురే। నాలుగుసార్లు నీళ్ళు। ఓం విష్ణుమావాహయామి ఓం మహావిష్ణుమావాహయామి ఓం సదా విష్ణుమావాహయామి ఓం వ్యాపినారాయణమావాహయామి। सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृत् ध्यान गम्यं वंदे विष्णुं भवभय हरं सर्व लोकैक నాథం। అలా మండపంలో పెట్టుకోండి। ఓం శ్రీ రమాసహిత శ్రీ సత్యనారాయణ స్వామినే నమః। ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి। అంతే సరిపోతుంది సార్। నమస్కారం చేసుకోండి। పెడితే చెప్పు। ఓం రమాసహిత శ్రీ సత్యనారాయణ స్వామినే నమః। ప్రాణ ప్రతిష్టాపన ముహూర్త శుభముహూర్తోస్తు. అలా ప్రతిమ మీద చేయండి. ఓం అసునీతే పునరస్మాచక్షుః పునః ప్రాణమిహనో దేహి భోగం జోక్తస్యేమ సూర్యముచ్చరం తమనుమతే మృళయానస్వస్తి అమృతం why ప్రాణామృతమాపః ప్రాణానేవ యదాస్థానముపహ్వయతే. ఓం అసునీతే పునరస్మాచక్షుః పునః ప్రాణమిహనో దేహి భోగం జోక్తస్యేమ సూర్యముచ్చరం తమనుమతే మృళయానస్వస్తి అమృతం why ప్రాణామృతమాపః ప్రాణానేవ యథాస్థానముపహ్వయతే. ఓం అసునీతే పునరస్మాచక్షుః పునః ప్రాణమిహనో సూర్యముచ్చరం తమనుమతే మృళయానస్వస్తి అమృతం why ప్రాణామృతమాపః ప్రాణానేవ యథాస్థానముపహ్వయతే. సాంగం సాయుధం సవాహనం సశక్తిం పత్ని పుత్ర పరివార సమేతం శ్రీ సత్యనారాయణమావాహయామి స్థాపయామి పూజయామి స్వామినః ప్రాణ ప్రతిష్టాపన ముహూర్త శుభముహూర్తోస్తు. అలా నమస్కారం చేసుకోండి. ధ్యాయేత్ సత్యం గుణాతీతం గుణత్రయ సమన్వితం లోకనాథం త్రిలోకేశం కౌస్తుభాభరణం హరిం పీతాంబరం నీలవర్ణం శ్రీవత్సపదభూషితం గోవిందం గోకులానందం బ్రహ్మాద్యైరపి పూజితం. ఓం శ్రీ సత్యనారాయణ స్వామినే నమః. ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి. ఓం సహస్రశీరుష పురుషః సహస్రాక్ష సహస్రపాత్ సభూమిం విశ్వతో వృత్వా అప్యతిష్ఠద్దశాంగులం. ఓం ఆవాహయామి. అలా ప్రతిమ మీద 4 సార్లు నీళ్లు చల్లండి. ఓం విష్ణుమావాహయామి ఓం మహావిష్ణుమావాహయామి ఓం సదా విష్ణుమావాహయామి ఓం వ్యాపి నారాయణమావాహయామి ఓం శ్రియమావాహయామి ఓం రమామావాహయామి. ఇప్పుడు పుష్పం చేతితో పట్టుకోండి అందరూ కూడా. ఓం పురుష ఏవేదకం సర్వం యద్భూతం యచ్చ భవ్యం ఉతామృతత్వస్యేశానః యదన్నేనాతిరోహతి. రమాసహిత శ్రీ సత్యనారాయణ స్వామినే నమః. రత్నసింహాసనార్థం పుష్పం సమర్పయామి. ఓం నమో నారాయణ అని ధ్యానం చేసుకుంటూ అలా పుష్పం ఆ ప్రతిమ దగ్గర వేసి నమస్కారం చేసుకోండి. అయిన తర్వాత స్వామివారి పాదాల దగ్గర నీళ్లు వేస్తున్నట్లుగా భావించి 4 సార్లు ఆ ప్రతిమ దగ్గర నీళ్లు చల్లండి. ఓం ఏతావానస్య మహిమా అతోజ్యాయాగుశ్చ పురుషః పాదోస్య విశ్వభూతాని త్రిపాదస్యామృతం దివి. రమాసహిత శ్రీ సత్యనారాయణ స్వామినే నమః. పాదయోః పాద్యం సమర్పయామి. చెప్తాను మళ్ళీ 4 సార్లు నీళ్లు చల్లండి. స్వామివారి చేతుల దగ్గర నీళ్లు వేస్తున్నట్లుగా భావించి ప్రతిమ దగ్గర 4 సార్లు నీళ్ళు. ఓం త్రిపాదోర్ధ్వబుధైత్ పురుషః పాదోస్యేహ భవాత్ పునః తతో విశ్వం వ్యక్రామతు శాసనానశనే అభి. రమాసహిత శ్రీ సత్యనారాయణ స్వామినే నమః. హస్తయోరర్ఘ్యం సమర్పయామి. మరలా 4 సార్లు నీళ్ళు చల్లండి. ఓం తస్మాద్ విరాడ జాయత విరాజో అధిపురుషః స జాతో అత్యరిచ్యత పశ్చాద్భూమిమథో పురః. రమాసహిత శ్రీ సత్యనారాయణ స్వామినే నమః. ముఖే ఆచమనీయం సమర్పయామి. అధ స్నానం. అలా మరలా స్నానం చేస్తున్నట్లుగా భావించి నీళ్ళు చల్లండి. యత్పురుషేణ హవిషా దేవా యజ్ఞమతన్వత వసంతో అస్యాసీదాజ్యం గ్రీష్మ యుద్మస్య రద్ధవిః. రమాసహిత శ్రీ సత్యనారాయణ స్వామినే నమః. స్నానం సమర్పయామి. అధ పంచామృత స్నానం. అలా పాలతోని ఓం అతో దేవావంతు నో యతో విష్ణుర్విచక్రమే పృథివ్యా సప్తదామభిః ఇదం విష్ణుర్విచక్రమే త్రేధా నిదదే పదం సమూఢమస్య పాగం సురే త్రీణి పదా విచక్రమే విష్ణుర్గోపాదాభ్యః తతో ధర్మాణి ధారయన్ విష్ణోః కర్మాణి పశ్యత యతో వ్రతాని పస్పసే ఇంద్రస్సయుజ్యः సఖా తద్విష్ణోః పరమం పదకం సదా పశ్యంతి సూరయన్యవో జాగృవాం సస్సమింధతే విష్ణోర్యత్పరమం పదం విష్ణోర్నుకం వీర్యాణి ప్రవోచం యః పార్థివాని విమమేన జాగుంసయో అస్కభాయదుత్తరగుం సధస్తం విచక్రమాణస్త్రేథోరుగాయో విష్ణోరరాటమసి విష్ణోః పృష్ఠమసి విష్ణోశ్నత్రేస్థో విష్ణోస్యోరసి విష్ణోర్ధ్రువమసి వైష్ణవమసి విష్ణవే త్వా తదస్య ప్రియమభిపాథో అస్యాం నరో యత్ర దేవయవో మదంతి. उरुक्रमस्य सहिवं दुरित्था विष्णोः पदे परमे मध्ववुत्सः प्रतद्विष्णुस्तवते वीर्याय मृगोण भीमः कुचरो गिरिष्ठाः यस्योरुशत्रुषु विक्रमणेष्वधिक्षयन्ति भुवनानि विश्वा परो मात्रया तनुवा वृधाननते महित्वमन्वश्नुवन्ति उभे ते विद्मरजसि पृथिव्या विष्णो देवत्वं परमस्य वित्से विचक्रमे पृथिवीमेष एतां क्षेत्राय विष्णुर्मनुषेदसस्यन् ध्रुवासो अस्य गिरयोजना समुरुक्षितिगुं सुजनिमाचकार त्रिर्देवः पृथिवीमेष एतां विचक्रमे सतच्च सम्महित्वा प्रविष्णुरस्तु तव सस्तवीयान् त्वेषगुह्यस्य स्थविरस्य नाम। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ अध पुरुषो ह वै नारायणो कामयतः प्रजासृजयेति नारायणात् प्राणो जायते मनः सर्वे जायते नारायणाद्रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणाद्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसि नारायणादेव समुत्पद्यन्ते नारायणा प्रवर्तन्ते नारायणे प्रलीयन्ते। ॐ अध नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावा पृथिव्यौ च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदगुं सर्वं यद्भूतं यच्च भव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति। ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्च वै नारायणस्याष्टाक्षरं पदमध्येति अनुपभ्रुवः सर्वमायुरेति विन्दते प्राजापत्यं राजस्पोषं गौपत्यं ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति एवं वेद। प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकार मकार इति तानेकधा समभरत्तदेतदोमिति यमुक्त्वा मुच्यते योगी जन्म संसारबन्धनात्। ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनं तस्मात् तदिदावमात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणं कारणरूपमकारपरब्रह्मोम एतदथर्वशिरो योधीते प्रातरधीयानो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति माद्यं दिनमादित्याभिमुखो दीयानः पञ्चपातकोपपातकात् प्रमुच्यते सर्ववेदपारायणपुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति य एवं वेद इत्युपनिषतो। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ एकाक्षरं त्वक्षरितासि सोमे सुषुम्नयाचीहि मृडीन एकः त्वं विश्वभूर्भूतपतिः पुराणः पर्जन्य एको भुवनस्य गोप्ता। विश्वे निमग्नः पदवी कवीनां त्वं जातवेदा भुवनस्य नाथः। अजस्त्वमग्रे स हिरण्यरेता यज्ञस्त्वमेवैकविभुः पुराणः। प्राणप्रसूतिर्भुवं त्वं विश्वभूर्यो निरपागुं सुगर्भः कुमार एको विसिकः सुधन्वा। वितत्य बाणं तरुणार्कवर्णं व्योमान्तरे भासि हिरण्यगर्भः। भासा त्वया व्योम्नि कृतं विमानं तार्क्ष्यः कुमारस्त्वमरिष्टनेमिः। त्वं वज्रभृद्भूतपतिस्त्वमेव कामः प्रजानां निहितासि सोमे। स्वाहा स्वधा यच्च वषट्करोति रुद्रः पशूनां गुहया निमग्नः। धाता विधाता पवनः सुपर्णो विष्णुर्वराहो रजनीरहश्च। भूतं भविष्यत्कृतविक्रयश्च कालक्रमस्त्वं परमाक्षरञ्च। अर्चो यजोगुंसि प्रसवन्ति वक्त्रात् सामानि सम्राट् वसुरन्तरिक्षम्। त्वं यज्ञनेता हुतभुग्विभुश्च रुद्रस्तथादित्यगणावसुश्च। स एष देवोऽम्बरयाणचक्रे अभ्येत्यतिष्ठेत तमो विनद्यन्। हिरण्मयं यस्य विभाति सर्वं व्योमान्तरे रश्मिमयगुं सुनाभिः। स सर्ववेत्ता भुवनस्य गोप्ता नाभिर्जनानां जनिता प्रजानां रोदास्य होता विचितिः क्रतूनां। प्रजापतिश्चन्द्रमयो निगर्भः। सामैश्च साङ्गं विरजस्कबाहुं हिरण्मयं वेदविदां वरिष्ठं। यमध्वरे ब्रह्मविदस्तु वन्ति सामैर्यजुर्भिः क्रतुभिस्त्वमेव। वग्गुस्त्रीकुमागुस्त्वं च कुमार एकस्त्वगुं हि कुमार यन्नभूतस्त्वमेव। त्वं वज्रभृद्भूतपतिस्त्वमेव कामः प्रजानां निहितासि सोमे। स्वाहा स्वधा यच्च वषट्करोति रुद्रः पशूनां गुहया निमग्नः। मित्रस्सुपर्णश्चन्द्र इन्द्रो दरुद्रस्त्वष्टा विष्णुस्तविता गोपतिस्त्वं। त्वं विष्णुर्भूतानि सुमंगलीर्यं वधूरिमागुं समेत पश्यता। सौभाग्यमस्यैतत्त्वायादास्तं विपरेतना। रमायै नमः। वस्त्रयुग्मं समर्पयामि। ॐ तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा यजन्त। रमासहित श्री सत्यनारायण स्वामिने नमः। यज्ञोपवीतं समर्पयामि। चंदनं चल्లండి। तस्माद्यज्ञात् सर्वहुतः संभृतं वृषदाज्यं पशोगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये। चंदनं रमासहित श्री सत्यनारायण स्वामिने नमः। दिव्यश्री चंदनं समर्पयामि। आभरणं समर्पयामि। तस्माद्यज्ञात् सर्वहुतः अर्चस्सामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् यजुस्तस्मादजायत। ओ पुष्पं తీసుకొని పుష్పం। రమాసహిత శ్రీ సత్యనారాయణ స్వామినే నమః। ఆభరణార్థం పుష్పం సమర్పయామి। అలా నలుగురు కూడా చేతిలో పుష్పం పట్టుకోండి। तस्मादश्वाजायन्त एके चोभयादतः गावो हजग्निरे तस्मात् तस्मादश्वाजायन्त एके चोभयादतः गावो हजग्निरे तस्मात् तस्माज्जाता जावयः। पुष्पं। रमासहित श्री सत्यनारायण स्वामिने नमः। पुण्यपुष्पाणि समर्पयामि। ఇవన్నీ నీట్గా పడతాయి, అందుకే అందులో పెట్టి తీసుకున్నాను. అమ్మకు నాకు అంతే. స్లోలీ స్లోలీ కొంచెం మెల్లమెల్లగా అలా చేయాలి. మండపం మీద వేసేసి ఫోటో మీద అవ్వలేదు. స్టాండ్ ఉండదేమో. అలా కూర్చొని పుష్పాలతో పూజ చేస్తుండండి మనసులో ఓం నమో నారాయణ. ఏకే చో భయాదతః గావో హజగ్నిరే తస్మాత్ తస్మాజ్జాత అజావయః. అలాగా కలస మీద పూజ చేస్తుంది మనసులో ఓం నమో నారాయణాయ కానీ. ఆయ నమః పాదౌ పూజయామి. ఓం గోవిందాయ నమః గుల్పౌ పూజయామి. ఓం ఇందిరాపతయే నమః జంఘే పూజయామి. ఓం అనఘాయ నమః జానుని పూజయామి. ఓం జనార్దనాయ నమః ఊరు పూజయామి. ఓం విష్ణరస్రవసే నమః కటిం పూజయామి. ఓం కుక్షిస్థాఖిల భువనాయ నమః ఉదరం పూజయామి. ఓం లక్ష్మీ వక్షస్థలాలయాయ నమః వక్షస్థలం పూజయామి. ఓం శంఖచక్రగదాశారంగపాణయే నమః బాహూన్ పూజయామి. ఓం కంబుకంఠాయ నమః కంఠం పూజయామి. ఓం పూర్ణేందునిభవక్త్రాయ నమః వక్త్రం పూజయామి. ఓం కుందకుద్మలదంతాయ నమః దంతాన్ పూజయామి. ఓం నాశాగ్రమౌక్తికాయ నమః నాసికాం పూజయామి. ఓం సూర్యచంద్రాగ్నిధారిణే నమః నేత్రే పూజయామి. ఓం సహస్రశిరసే నమః శిరః పూజయామి. ఓం శ్రీ సత్యనారాయణ స్వామినే నమః సర్వాణ్యంగాని పూజయామి. ఓం నారాయణాయ నమః. ఓం నరాయ నమః. ఓం సౌరయే నమః. ఓం చక్రపాణయే నమః. ఓం జనార్దనాయ నమః. ఓం వాసుదేవాయ నమః. ఓం జగద్యోనయే నమః. ఓం వామనాయ నమః. ఓం జ్ఞానపంజరాయ నమః. ఓం శ్రీవల్లభాయ నమః. ఓం జగన్నాథాయ నమః. ఓం చతుర్మూర్తయే నమః. ఓం వ్యోమకేశాయ నమః. ఓం హృషికేశాయ నమః. ఓం శంకరాయ నమః. ఓం గరుడధ్వజాయ నమః. ఓం నారసింహాయ నమః. ఓం మహాదేవాయ నమః. ఓం స్వయంభువే నమః. ఓం భువనేశ్వరాయ నమః. ఓం శ్రీధరాయ నమః. ఓం देवकीपुत्राय नमः। ॐ पार्थसारथये नमः। ॐ अच्युताय नमः। ॐ शङ्खपाणये नमः। ॐ परं ज्योतिषे नमः। ॐ आत्मज्योतिषे नमः। ॐ अचञ्चलाय नमः। ॐ श्रीवत्साङ्काय नमः। ॐ अखिलाधाराय नमः। ॐ सर्वलोकपतिप्रभवे नमः। ॐ त्रिविक्रमाय नमः। ॐ त्रिकालज्ञानाय नमः। ॐ त्रिधाम्ने नमः। ॐ करुणाकराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वगाय नमः। ॐ सर्वस्मै नमः। ॐ सर्वेशाय नमः। ॐ सर्वसाक्षिकाय नमः। ॐ हरये नमः। ॐ शार्ङ्गिणे नमः। ॐ हरये नमः। ॐ शेषाय नमः। ॐ हलायुधाय नमः। ॐ सहस्रबाहवे नमः। ॐ अव्यक्ताय नमः। ॐ सहस्राक्षाय नमः। ॐ अक्षराय नमः। ॐ क्षराय नमः। ॐ गजारिघ्नाय नमः। ॐ केशवाय नमः। ॐ केशिमर्दनाय नमः। ॐ कैटवारये नमः। ॐ अविद्यारये नमः। ॐ कामदाय नमः। ॐ कमलेक्षणाय नमः। ॐ हंसशत्रवे नमः। ॐ अधर्मशत्रवे नमः। ॐ काकुत्साय नमः। ॐ खगवाहनाय नमः। ॐ नीलाम्बदद्युतये नमः। ॐ नित्याय नमः। ॐ नित्यतृप्ताय नमः। ॐ नित्यानन्ददाय नमः। ॐ सुराध्यक्षाय नमः। ॐ निर्विकल्पाय नमः। ॐ निरञ्जनाय नमः। ॐ ब्रह्मण्याय नमः। ॐ पृथिवीनाथाय नमः। ॐ पीतवाससे नमः। ॐ गुहाश्रयाय नमः। ॐ वेदगर्भाय नमः। ॐ विभवे नमः। ॐ विष्णवे नमः। ॐ श्रीमते नमः। ॐ त्रैलोक्यभूषणाय नमः। ॐ यज्ञमूर्तये नमः। ॐ अमेयात्मने नमः। ॐ वरदाय नमः। ॐ वासवानुजाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जितक्रोधाय नमः। ॐ समदृष्टये नमः। ॐ सनातनाय नमः। ॐ भक्तप्रियाय नमः। ॐ जगत्पूज्याय नमः। ॐ परमात्मने नमः। ॐ असुरान्तकाय नमः। ॐ सर्वलोकानामन्तकाय नमः। ॐ अनन्ताय नमः। ॐ अनन्तविक्रमाय नमः। ॐ मायाधाराय नमः। ॐ निराधाराय नमः। ॐ सर्वाधाराय नमः। ॐ धराधराय नमः। ॐ निष्कलङ्काय नमः। ॐ निराभासाय नमः। ॐ निष्प्रपञ्चाय नमः। ॐ निरामयाय नमः। ॐ भक्तवस्याय नमः। ॐ महोदाराय नमः। ॐ पुण्यकीर्तये नमः। ॐ पुरातनाय नमः। ॐ त्रिकालज्ञानाय नमः। ॐ विष्टरस्रवसे नमः। ॐ चतुर्भुजाय नमः। ॐ श्रीविष्णवे नमः। ॐ महाविष्णवे नमः। ॐ सदा विष्णवे नमः। ॐ व्यापिनारायणाय नमः। ॐ विष्णवे नमः। ॐ पुरुषाय नमः। ॐ सत्याय नमः। ॐ अच्युताय नमः। ॐ अनिरुद्धाय नमः। ॐ श्रियै नमः। ॐ धृत्यै नमः। ॐ पवित्र्यै नमः। ॐ प्रमोदायिन्यै नमः। ॐ हरिण्यै नमः। ॐ पौष्ण्यै नमः। ॐ क्षोण्यै नमः। ॐ मह्यै नमः। తమలపాకులు పెట్టుకుని ఇలా కుంకుమ ఇలా 3 వేలతో కుంకుమ తీసి ఓం శ్రీ నమః అని ధ్యానం చేసుకుంటూ అలా కుంకుమతో పూజ చేస్తుంది. ఓం ప్రకృత్యై నమః. ఓం వికృత్యై నమః. ఓం విద్యాయై నమః. ఓం సర్వభూతహితప్రదాయై నమః. ఓం శ్రద్ధాయై నమః. ఓం విభూత్యై నమః. ఓం సురభ్యై నమః. ఓం పరమాత్మికాయై నమః. ఓం వాచే నమః. ఓం పద్మాలయాయై నమః. ఓం పద్మాయై నమః. ఓం శుచయే నమః. ఓం స్వాహాయై నమః. ఓం స్వధాయై నమః. ఓం సుధాయై నమః. ఓం ధన్యై నమః. ఓం హిరణ్మయై నమః. ఓం లక్ష్మ్యై నమః. ఓం నిత్యపుష్టాయై నమః. ఓం విభావర్యై నమః. ఓం ఆదిత్యై నమః. ఓం దిత్యై నమః. ఓం దీప్తాయై నమః. ఓం వసుధాయై నమః. ఓం వసుధారిణ్యై నమః. ఓం కమలాయై నమః. ఓం కాంతాయై నమః. ఓం క్షమాయై నమః. ఓం క్షీరోద సంభవాయై నమః. ఓం అనుగ్రహపరాయై నమః. ఓం బుద్ధయై నమః. ఓం అనగాయై నమః. ఓం హరివల్లభాయై నమః. ఓం అశోకాయై నమః. ఓం అమృతాయై నమః. ఓం దీప్తాయై నమః. ఓం లోకశోక వినాశిన్యై నమః. ఓం ధర్మనిలయాయై నమః. ఓం కరుణాయై నమః. ఓం లోకమాత్రే నమః. ఓం పద్మప్రియాయై నమః. ఓం పద్మహస్తాయై నమః. ఓం పద్మాక్ష్యై నమః. ఓం పద్మసుందర్యై నమః. ఓం పద్మోద్భవాయై నమః. ఓం పద్మముఖ్యై నమః. ఓం పద్మనాభప్రియాయై నమః. ఓం పద్మమాలాధరాయై నమః. ఓం దేవ్యై నమః. ఓం పద్మిన్యై నమః. ఓం పద్మగంధిన్యై నమః. ఓం పుణ్యగంధాయై నమః. ओं सुप्रसन्नायै नमः। ओं प्रसादाभिमुख्यै नमः। ओं प्रभायै नमः। ओं चन्द्रवदनायै नमः। ओं चन्द्रायै नमः। ओं चन्द्रसहोदर्यै नमः। ओं चतुर्भुजायै नमः। ओं चन्द्ररूपायै नमः। ओं इन्दिरायै नमः। ओं इंदुशीतलायै नमः। ओं आह्लादजनन्यै नमः। ओं पुष्ट्यै नमः। ओं शिवायै नमः। ओं शिवङ्कर्यै नमः। ओं प्रीतिपुष्करिण्यै नमः। ओं शान्तायै नमः। ओं शुक्लमाल्याम्बर्यै नमः। ओं भास्कर्यै नमः। ओं बिल्वनिलयायै नमः। ओं वरारोहायै नमः। ओं यशस्विन्यै नमः। ओं उदाराङ्गायै नमः। ओं हरिण्यै नमः। ओं हेममालिन्यै नमः। ओं धनधान्यकर्त्र्यै नमः। ओं सिद्धये नमः। ओं श्रैणसौम्यायै नमः। ओं शुभप्रदायै नमः। ओं नृपवेस्मगतानन्दायै नमः। ओं वरलक्ष्म्यै नमः। ओं वसुप्रदायै नमः। ओं शुभायै नमः। ओं हिरण्यप्राकारायै नमः। ओं समुद्रतनयायै नमः। ओं जयायै नमः। ओं मङ्गलायै नमः। ओं देव्यै नमः। ओं विष्णुवक्षस्थलस्थितायै नमः। ओं विष्णुपत्न्यै नमः। ओं प्रसन्नाक्ष्यै नमः। ओं नारायणसमाश्रितायै नमः। ओं दारिद्र्यध्वंसिन्यै नमः। ओं देव्यै नमः। ओं सर्वोपद्रववारिण्यै नमः। ओं नवदुर्गायै नमः। ओं महाकाल्यै नमः। ओं ब्रह्मविष्णुशिवात्मिकायै नमः। ओं त्रिकालज्ञानसम्पन्नायै नमः। ओं भुवनेश्वर्यै नमः। ओं श्रियै नमः। ओं रमायै नमः। अष्टोत्तरनामभिः नानाविधपरिमळ कुङ्कुमार्चन पूजान् समर्पयामि। ओं यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरुपादा उच्येते। ओं परोमात्रया तनुवा वृधाननते महित्वमन्वश्नुवन्ति उभे ते विद्मर्दसि पृथिव्या विष्णो देवत्वं परमस्य वित्से। रमासहित श्री सत्यनारायण स्वामिने नमः। धूपं दर्शयामि। ॐ ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैस्यः पद्भ्यागुं शूद्रो अजायत। रमासहित श्री सत्यनारायण स्वामिने नमः। దీపం దర్శయామి. అలా ముందు పెట్టేసి 2 సార్లు నీళ్ళు. ధూపదీపానంతరం అర్ఘ్యం సమర్పయామి. ఆచమనీయం సమర్పయామి. నైవేద్యం. चंद्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च तुलसी। चंद्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत। रमासहित श्री सत्यनारायण स्वामिने नमः। अर्चना कैंकर्य साफल्यता सिद्ध्यर्थं सर्वशान्त्यर्थं स्वामिनः महानैवेद्य सहित विशेष फलोपहार सहित आर्धनालिकेरान् निवेदयामि। అలా 5 సార్లు ఇలా ప్రసాదం స్వామికి నివేదన చేస్తున్నట్లుగా 5 సార్లు చూపించు. ఓం ప్రాణాయ స్వాహ, ఓం అపానాయ స్వాహ, ఓం వ్యానాయ స్వాహ, ఓం ఉదానాయ స్వాహ, ఓం సమానాయ స్వాహ, ఓం బ్రహ్మణే స్వాహ. అయిన తర్వాత 2 సార్లు నీళ్ళు చల్లండి. మధ్య మధ్య పానీయం సమర్పయామి. కలస మీద मध्ये मध्ये पानीयं समर्पयामि। हस्तौ प्रक्षालयामि, पादौ प्रक्षालयामि, पुनराचमनीयं समर्पयामि। ॐ नाभ्यासीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुं अकल्पयन्। అలా కలసకి చూపించి పక్కన రమాసహిత శ్రీ సత్యనారాయణ స్వామినే నమః. సదక్షిణాకం ముఖశుద్ధ్యర్థం తాంబూలాది సర్వోపచారాన్ సమర్పయామి. అయిన తర్వాత.